गणेशपुराणम् उपासनाखण्ड 89तमोऽध्यायः। कामस्य मदनस्य पुनर्जन्म शेषस्य कथा। गणेश उवाच यद्यत्ते प्रार्थितं काम तत्तत्ते भविताखिलम्। रमोदराजनिं प्राप्य साङ्गस्त्वं सर्वसुन्दरः। भविता सर्वमान्यश्च त्रैलोक्यविजयी तथा। पुष्पं फलं किसलयं कामिन्यवयवामरोत्। उद्बोधकाणि ते सन्तो ज्योत्स्ना चन्दन नीरजे। मरालाण्डज शब्दश्च जेतास्येतैर्हरादिकान्। दर्शनात् स्मरणादेशां मनस्यपि भविष्यसि। मनोभूस्मृतिभूरेवं नामापि स्याज्जनेषु ते। अविस्मृतिर्मच्चरणे दृढा भक्तिश्च ते भवेत्। स्मृताहं पुरतस्यां ते महत्कार्ये उपस्थिते। ब्रह्मोवाच एवं तस्मै वरं दत्त्वा कामायथ गजाननः। अन्तर्दधे महाभाग पश्यत्सु च सुरर्षिषु। तत्र कामो महामूर्तिं गणेशस्य तथाविधां सम्पाद्य स्थापयामास पूजयामास तां तदा। रतिनिर्मितपक्वान्नैर्मोदकैर्लड्डुकादिभिः महोत्कटेति नामास्ये तेजस्त्वित्वा करोत्। प्रासादं निर्ममेकान्तं रत्नस्तम्भविराजितं। रुक्मिण्या उदराज्जातस्त्यक्तो दैत्येन वारिधो। मत्स्येन गिलितस्तत्र समत्स्यो धीवरैस्ततः। शम्बरायार्पितेनापि मायावत्ये निवेदितः। विभिन्नेऽस्मिंस्तदुदरन् निर्गतो वर्धितस्तया। विभिन्नेऽस्मिंस्तदुदरान् निर्गतो वर्धितस्तया। तारदो कथयत्तस्यै कामोऽयं वर्धितस्त्वया। उपदिष्टोऽनेकमायाः शम्बरं स ततोऽबधीत्। गणेशस्य प्रसादेन बहूनेको व्यजिज्ञत। मायावत्या शिक्षिताभिर्मायाभिर्बहुभिश्च सह। प्रद्युम्न इति विख्यातः सरस्वत्या पुरं यया। सर्वदेवेषु मान्यश्च त्रैलोक्यजयकारकः। गजानन प्रसादेन बभूवानन्दनिर्वृतः। रुक्मिणी प्रभृतिस्त्रीभिर्दृष्टकृष्ण इवापरः। तत उत्थाय याताभिर्लज्जिताभिः समन्ततः। बुद्ध्वा पुत्रं नारदस्य वाक्येन मुमुदुश्चताः। आलिलिङ्गोस्तमभ्येत्य प्रणनाम रतिश्चताः। सर्वा पुरी हर्षयुता तस्मिन् याते बभूवसा। क उवाच एवं जनस्थानगत गणेशस्य महामुने। महिमा कथितो यत्र रामेणाच्छेदिनासिका। शोपणक्य
स्नतस्तत्तु नाम्नाख्यातं तु नासिकम् तत्राद्यापि दृश्यन्त उपलामोदका इव एवं नारादितस्तेन कामेनासौ गजाननः षडक्षरेण मन्त्रेण शेषेणाराधितो यथा रतिश्च मदनश्चापि ननन्दतुरोभौ यथा व्यासोच कथमाराधितो ब्राह्मन् शेषेणासौ गजाननः किमर्थं किं च तेनाप्तं सुप्रसन्नाद् गजाननात् एतत् सविस्तरं ब्रूये पृच्छतश्चतुरानन प्रष्टो श्रोतुश्च वक्तुश्च यत् पुण्यं विवर्धते ब्रह्मोवाच सम्यक् पृष्टं त्वया ब्राह्मन् कथयामि कथामृतं शृणुष्व वहितो भूत्वा सर्वं सत्यवती सुत कस्मिंश्चित् समये शम्भुः पार्वत्या सहितो मुनिं सुखासीनो गिरिवरे रम्यस्वानुशिलोचये नानाद्रुमलताकीर्णे निर्जरारावशब्दिते गुञ्जन्ति भ्रमरा यत्र रुक्मपङ्कजवासिनः चम्पका शोकबकुल मालती कुसुमानिलः आनन्दयति चित्तानि वसतां यस्य शेखरे आययोस्तत्र गन्धर्वा अप्सरो यक्ष किन्नराः देवाश्च मुनयो नागास्तं द्रष्टुं गिरिजापतिम् केचित्तं प्रणिपातेन साष्टाङ्गेनाभ्यवादयन् उच्चैर्जगोश्च गन्धर्वा ननृतोश्चाप्सरोगणाः पुपूजुस्तं दशभुजं व्याघ्राजेन धरं हरम् नन्दिभृङ्गि गणाकीर्णं बालचन्द्रत्रिशूलिनं भस्माङ्गं शेषशिरसं शङ्करं वृषभध्वजम् अपरैरर्चितं देवम् उपचारैर्मणोमयैः निमील्य नयने तस्तुः केचित् ध्यानपरायणाः वसिष्ठो वामदेवश्च जमदग्निस्त्रितो द्विजः अत्रिकन्वो भरद्वाजो गौतमाद्या मुनीश्वराः तुष्टुवुर्विविधैस्तोत्रैस्तत्र तं पार्वतीपतिम् स्तुवत्स्तु तेषु मुनिषु शेषो गर्वपरं ययो अहमेव श्रेष्ठतरो लोकेषु त्रिषु नापरः यतः श्रेष्ठतरः शम्भोस्तस्याहं शिरसि स्थितः यतः श्रेष्ठतरः शम्भोस्तस्याहं शिरसि स्थितः धराधरण सामर्थ्यं मयि नान्यत्र कुत्रचित् वासुके रज्जुभूतान्मत् कुलीनादमृतं सुरैः प्राप्तं ततोऽमरत्वं च तस्मान्नान्योऽस्ति मत्परः तद्धृदिस्तं तदा गर्वं ज्ञात्वा शम्भुत्रिलोककृत् विज्ञाय किल तूष्णीमुत्तस्थो सहसा शिवः आस्फालयद्धरापृष्ठे शेषं तादृशगर्वितम् एकैको मस्तकस्तस्य दशधाभवत् मूर्छितप्रहरार्धं स गतप्राण इवाभवत् ततः प्रवृत्त
मृत्यसौ जातः सहस्रफणीमण्डितः जीवशेष शोषोचाथ शेषो शेषा हि भूषणः अलङ्करण भूतोऽहं त्रैलोक्येशहरस्य इमावस्थां सम्प्राप्तो न जाने केन कर्मणा चलितुं नैव शक्नोमि पक्षहीन इवाण्डजः किं करोमि क्व गच्छामि को मे त्रार्थाधूना भवेत् को मे निजपदं प्राप्ता उपायं कथयेच्छुभम् को वा मे पनयेत् दुःखम् इति चिन्तापरस्तु सः ददर्श तेन मार्गेण गच्छन्तं नारदं मुनिम् जहर्ष किञ्चिन्नागेन्द्रः स्वप्नं प्राप्येव भिक्षुकः अतिकष्टामवस्थां तां नारदो लोकयत्पुरः निश्चेष्टं निरनुश्वासं ध्याननिष्ठं यथा मुनिम् अशेषविषयज्ञोऽपि शेषं पप्रच्छ नारदः अशेषविषयज्ञोऽपि शेषं पप्रच्छ नारदः इति श्रीगणेशपुराण उपासनाखण्डे 89तमोऽध्यायः।